इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। प्रधानमन्त्री अद्य देशस्य विकसित भारत संकल्प यात्रायाः लाभार्थिनः सम्बोधितवान्। प्रधानमन्त्रिणा निगदितं यत् भारतस्य समग्र दैशिकोत्पादस्य 7.7% वृद्धिः विगतेषु 10 वर्षेषु विहितानां परिवर्तनकारी संशोधनानां परिणामो विद्यते। राष्ट्रियान्वेषणाभिकरणेन कर्णाटक महाराष्ट्रयोः 44 स्थानेषु ISIS इत्यस्य आतंकी समूह सम्बद्धस्य प्रकरणस्य सहसान्वीक्षणं विहितम्। ऋतुपरिवर्तन सूचकाङ्के भारतं सप्तमं स्थानं भजते। अपि च अद्य मुम्बय्याः वानखेड़े क्रिकेट क्रीडाङ्गणे महिलानां 20-20 अन्ताराष्ट्रिय क्रिकेट प्रतिस्पर्धायाः श्रृंखलायाः द्वितीया प्रतिस्पर्धा भारत इंग्लैंड देशयोर्मध्ये भविष्यति। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्रिणा नरेन्द्र मोदिना उक्तं यत् विधानसभा निर्वाचनानां परिणामात् सिद्धम् अभवत् यत् देशं केन्द्र प्रशासने अपि च प्रशासनस्य योजनासु विश्वासं वर्तते। अद्य दृश्य श्रव्य परान्तर्जालीय माध्यमेन विकसित भारत संकल्प यात्रायाः लाभार्थिनः सम्बोधयता तेनोक्तं यत् यात्रेयं देशस्य प्रत्येकं नागरिकाणां समीपं प्राप्तुं विनम्र प्रयासो वर्तते। प्रधानमन्त्रिणा उक्तं यत् देशस्य प्रत्येक निर्धनः वञ्चित जनः च तस्य कृते पूज्ययोगः स्तः। श्रीमोदिना नमो दीदी इत्यभियानस्य विषये अपि प्रोदीरितं यत् असौ अस्य देशस्य भगिन्यः नमो दीदी इत्यभियानेन स्वयं सहाय्य समूहानां च माध्यमेन लखपति दीदी इति निर्मातुम् इच्छति। प्रधानमन्त्रिणा उक्तं यत् विकसित भारत संकल्प यात्रा तान् जनान् प्रति प्राप्तुम् एका सशक्त स्वरूपा अस्ति ये प्रशासनस्य योजनाभ्यः वञ्चिताः जाताः। प्रधानमन्त्रिणा कथितं यत् यात्रावधौ 7 कोटितोप्यधिकाः जनाः मोदी की गारंटी इति यानं सम्प्राप्तवन्तः। एतैः वाहनैः 35 लक्षतोप्यधिकानि आयुष्मान स्वास्थ्य पत्राणि वितीर्णानि। श्रीमोदिना भणितं यत् विभिन्न स्थानेषु मोदी की गारंटी इति वाहनस्य भव्य स्वागतं सहैव केषुचित् स्थानेषु पञ्चायतेषु च एतेषां वाहनानां स्वागतार्थं स्वागत समितेरपि निर्माणं जातम्। प्रधानमन्त्रिणा युवभिः स्वास्थ्ये पोषणे च ध्यानं प्रदातुम् आग्रहं कृतवान्। अस्मिन् अवसरे सूचना प्रसारण मन्त्रिणा अनुराग सिंह ठाकुरेण उक्तं यत् विगतेषु केषुचित् सप्ताहेषु 4,000,000 शिविरेषु 20 लक्षाधिकैककोटिं यावत् जनाः उपस्थिताः आसन्। तेनोक्तं यत् यूनः अनया यात्रया प्रौद्योगिकीय माध्यमेन अपि संलग्नाः भवन्ति अपि च भारतं विकसित राष्ट्र निर्मातुं संकल्पम् अपि स्वीकुर्वन्ति। प्रधानमन्त्रिणा निगदितं यत् भारतस्य समग्र दैशिकोत्पादस्य 7.7% वृद्धिः विगतेषु 10 वर्षेषु विहितानां परिवर्तनकारी संशोधनानां परिणामो विद्यते। श्रीमोदी वक्तव्यमिदं गुजरातस्य राजधान्यां गान्धीनगरे इन्फिनिटी फोरम इत्येतस्य द्वितीय संस्करण समारोहे कथितवान्। प्रधानमन्त्रिणा प्रावोचत् यत् युव प्रतिभा माध्यमेन अद्य राष्ट्रं वैश्विक क्षमतायाः केन्द्रं जातम्। असौ विगतेषु 10 वर्षेषु विभिन्न क्षेत्रेषु जातायाः वृद्धेः चर्चां कुर्वन् भणितवान् यत् अद्य देशे सर्वाधिकं वैविध्य परिपूर्णानि व्यापारिक सौविध्यानि समुपलब्धानि सन्ति। प्रियाः श्रोतारः, संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रियान्वेषणाभिकरणेन कर्णाटक महाराष्ट्रयोः 44 स्थानेषु सहसान्वीक्षणोपरान्तम् ISIS इत्यस्य आतंकी समूह सम्बद्धस्य
षड्यन्त्रविषयस्य प्रकरणे महाराष्ट्रस्य पुणेनगरतः अद्य 13 जनाः निगडिताः। आतंकी विरोधिना अनेन अभिकरणेन महाराष्ट्रस्य कर्णाटकस्य च आरक्षिदलेन सह एतेषु स्थानेषु सहसा निरीक्षणं विहितम्। 44 स्थलेषु अधिकारिभिः कर्णाटकस्य एकस्य स्थानस्य, पुणे नगरस्य स्थानद्वयस्य, ठाणे ग्रामीणस्य 31 स्थानस्य, ठाणे नगरस्य 19, भयन्दरस्य एकस्य च स्थानेषु अन्वेषणं कृतम्। प्रकरणमिदं प्रतिबन्धितस्य आतंकी संघटनस्य अलकायदा ISIS इत्यनयोः हिंसक विचार परम्पराम् आधृत्य आपराधिक षड्यन्त्रेण संयोजितम् अस्ति। ऋतुपरिवर्तन सूचकाङ्के भारतं 7मं स्थानं भजते। भारतं सम्प्रत्यपि ऋतुपरिवर्तन दिशि सर्वाधिकं प्रयासरतानां देशानां सूच्यां वर्तते। दुबय्यां वैश्विक जलवायु सम्मेलने दत्तांशानुसारं भारतं नैरन्तर्येण 5 वर्षात् शीर्ष 10 देशेषु एकमस्ति। ऋतुपरिवर्तन सूचकाङ्के कार्बनोत्सर्जनस्य न्यूनीकरणस्य विषये 63 देशानां यूरोपीय संघस्य च प्रयासानाम् आकलनं क्रियते। 90% ग्रीनहाउस वायूनाम् उत्सर्जनम् एतेषु देशेषु एव जायते। अस्मिन् सूचकाङ्के चीनदेशः 51तमे अपि च अमेरिकादेशः 57तमे स्थाने स्तः। गजायां तात्कालिक मानवीय युद्धविरामस्य अभ्यर्थनम् अवलम्ब्य संयुक्त अरब अमीरातेन संयुक्त राष्ट्र सुरक्षा परिषदि प्रस्ताविते प्रस्तावे वीटो इति जातः। सुरक्षा परिषदः समग्रेषु 15 सदस्येषु 13 सदस्याः प्रस्तावपक्षे मतदानं कृतवन्तः, यस्तु अमेरिकादेशः एतस्य विरोधे मतदानं कृतं। तत्रैव ब्रिटेनदेशः सम्पूर्णायां प्रक्रियायाम् अनुपस्थितो अभवत्। संयुक्त राष्ट्रस्य महासचिवेन एंटोनियो गुटेरेस इत्यनेन मासद्वयं यावत् प्रचल्यमाणात् युद्धात् वैश्विक संकटस्य विषये सञ्चेतितः कृतः। तदुपरान्तं मतदानमिदं सञ्जातम्। गुटेरेसः कथितवान् यत् गजायां स्थितिः शीर्षस्तरे अस्ति। अयं समयः काठिन्यपदक्षेपस्य वर्तते, यतोहि विश्वस्य दृष्टिः अस्मिन् अस्ति। रक्षामन्त्री राजनाथ सिंहः प्रावोचत् यत् भारतं विश्वस्य प्रवर्धमाना प्रमुखा अर्थव्यवस्था अस्ति। अस्य वृद्धिः विश्वस्य अन्येषु देशेष्वपि सकारात्मक प्रभावम् उत्पादयिष्यति। एतदर्थमेव भारतं ग्रोथ इंजन इति कथ्यते, यत् उचितमपि अस्ति। श्री सिंहः उद्योगमण्डलस्य फिक्की इत्येतस्य 99तमं वार्षिक सम्मेलनं सम्बोधयन् आसीत्। अद्य मुम्बय्याः वानखेड़े क्रिकेट क्रीडाङ्गणे महिलानां 20-20 अन्ताराष्ट्रिय क्रिकेट प्रतिस्पर्धायाः श्रृङ्खलायाः द्वितीया प्रतिस्पर्धा भारत इंग्लैंड देशयोर्मध्ये भविष्यति। प्रतिस्पर्धायाः प्रसारणं सायं 7:00 भविष्यति। अन्ते च मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री अद्य देशस्य विकसित भारत संकल्प यात्रायाः लाभार्थिनः सम्बोधितवान्। प्रधानमन्त्रिणा निगदितं यत् भारतस्य समग्र दैशिकोत्पादस्य 7.7% वृद्धिः विगतेषु 10 वर्षेषु विहितानां परिवर्तनकारी संशोधनानां परिणामो विद्यते। राष्ट्रिय अन्वेषणाभिकरणेन कर्णाटक महाराष्ट्रयोः 44 स्थानेषु ISIS इत्यस्य आतंकी समूह सम्बद्धस्य प्रकरणस्य सहसान्वीक्षणं कृतम्। ऋतु परिवर्तन सूचकाङ्के भारतं 7मं स्थानं भजते। अपि च अद्य मुम्बय्याः वानखेड़े क्रिकेट क्रीडाङ्गणे महिलानां 20-20 अन्ताराष्ट्रिय क्रिकेट प्रतिस्पर्धायाः श्रृङ्खलायाः द्वितीया प्रतिस्पर्धा भारत इंग्लैंड देशयोर्मध्ये भविष्यति इति वार्ताः।